वेल्कम् टु दैवास् दैविकम् श्रीराजराजेश्वर्यष्टकम् अम्बा शाम्भवि चन्द्रमौळी रभला अपर्णा उमा पार्वती काली हैमवती त्रिनयनी कात्यायनी भैरवी सावित्री नवयौवना शुभकरी साम्राज्यलक्ष्मिप्रदा चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी मोहिनी देवता त्रिभुवनी आनन्दसन्दायिनी वाणी पल्लवपाणि वेणुमुरली गानप्रिया लोलिनी कल्याणी वुडुराजबिम्बवदना धूम्राक्षसंहारिणि चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बानूपुररत्नकङ्कनधरी केयूरहारावली जातीचम्पकवैजयन्ती लहरी ग्रैवेयकैराजिता, वीणा वेणुविनोदमण्डितकरा वीरासने संस्थिता परदेवता भगवती श्रीराजराजेश्वरी अम्बारौद्रिणी भद्रकाली बगला ज्वालामुखी वैष्णवी ब्रह्माणी त्रिपुरान्तकी सुरनुता

छिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बाशूलधनुकुशाङ्कुशधरी अर्धेन्दुबिम्बाधरी वाराही मधुकैडबप्रशमनि वाणी रमासेविता मल्लाध्यासुरमुकदैत्यमथनी माहेश्वरी चाम्बिका चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बा सृष्टिविनाशपालनकरी आर्याविसंशोभिता गायत्री प्रणवाक्षरामृतरसः पूर्णानुसन्धिकृता ओङ्कारी विनता सुतार्चितपदा उद्दण्डदैत्यापहा परदेवता भगवती श्रीराजराजेश्वरी अम्बाशाश्वत आगमादिविनुता आर्या महादेवता या कांत जननी या वै जगन्मोहिनी या पञ्चप्रणवादिरेप जननी या चित् कलामालिनी चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बा पालितभक्तराजधनिशम् अम्बाष्टकं यः पठेत् अम्बा लोलकटाक्षवीक्षलललितं चैश्वर्यमव्याहतम् अम्बा पावनमन्त्रराजपठना दन्ते च मोक्षप्रधा चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी